हिरण्यवर्णां वर्गणीं सुवर्णरजसजां हिरण्मयीं लक्ष्मीं जातवेदो महामहा तां मावजातवेदो लक्ष्मीमनपदामिनीः यस्यां हिरण्यं विद्येयं ध्यायामि आवाहयामि महालक्ष्मी नमः आसनं समर्पयामि महालक्ष्मी नमः पादयोः पाद्यं समर्पयामि महालक्ष्मी नमः हस्तयोः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि महालक्ष्मी नमः गोत्रवस्तुवः शुद्धोदकस्नानं समर्पयामि स्नानानन्तराचमनीयं समर्पयामि वस्त्रैर्यावरणार्थे हस्तदानं समर्पयामि दिव्यपरिमलगन्धान् धारयामि गन्धस्योपरि समर्पयामि समर्पयामि पुष्पैः पूजयामि। ॐ महालक्ष्मी नमः ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ सुजये नमः ॐ स्वाहायै नमः ॐ सुधायै नमः ॐ सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मय्यै नमः ॐ लक्ष्मी नमः ॐ नित्यवृत्तायै नमः ॐ विभावत्यै नमः ॐ अदित्यै नमः ॐ दित्यै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ प्रसारण्यै नमः ॐ कमलायै नमः ॐ कान्तायै नमः ॐ कामाक्ष्यै नमः ॐ क्षीरासन्तरायै नमः ॐ अनुग्रहप्रदायै नमः ॐ दुर्गये नमः ॐ अनन्तायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्ष्यै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोत्तमायै नमः ॐ पद्मवत्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मकन्दिन्यै नमः ॐ पुण्यकायै नमः ॐ सुप्रसन्नायै नमः ॐ प्रभावविमुक्त्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्दिरायै नमः ॐ इन्दुशीतलायै नमः ॐ आह्लादकर्यै नमः ॐ बुद्ध्यै नमः ॐ शिवायै नमः ॐ शिवकर्यै नमः ॐ सत्यै नमः ॐ विमलायै नमः ॐ पुष्पायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ प्रीतिपुष्करण्यै नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ श्रीमहेयायै नमः ॐ परारोहायै नमः ॐ यशस्विन्यै नमः ॐ वसुन्धरायै नमः ॐ उदाराङ्गायै नमः ॐ हिरण्यै नमः ॐ हेममालिन्यै नमः ॐ सर्वाण्यकर्यै नमः ॐ सिद्धायै नमः ॐ नमः ॐ शुभप्रदायै नमः ॐ शुभक्षणायै नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदायै नमः ॐ सुखायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ जयायै नमः ॐ मङ्गलादेव्यै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाख्यै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रववारण्यै नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नायै नमः ॐ भुवनेश्वर्यै नमः ॐ महालक्ष्म्यै नमः ॐ धान्यलक्ष्म्यै नमः ॐ सन्तानलक्ष्म्यै नमः ॐ सौभाग्यलक्ष्म्यै नमः ॐ विजयलक्ष्म्यै नमः ॐ वीर्यलक्ष्म्यै नमः ॐ महालक्ष्म्यै नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि, धूपमाघ्रापयामि। ॐ दूरदूरदूरन्दूरमयोः पाण्डूरदिगन्दूरवयं वयं दूर्वाभद्रं धूपमाघ्रापयामि, प्रत्यक्षदीपं दर्शयामि, धूपदीपानि समर्पयामि। वत्सरेकगोदेवताभ्यो नमः। सञ्जीवतां घोरं निवेदयामि। निवेद्यानन्तरात्मने समर्पयामि। समर्पयामि। रक्ष रक्षान्धारयामि।